सर्वेभ्यः नमो नमः। मम नाम शिंदे अमोलः अस्ति। लातूरनगरे शारदा संस्कृत क्लासेस् इति नाम्ना विशेषवर्गम् 8मी कक्षातः 10मी कक्षापर्यन्तं तथा च 12 कक्षायाः छात्राणां कृते BMS छात्राणां कृते अपि पाठयामि। एषः महोदयः आदरणीय माननीय अखिलेजी शर्मा महोदयः वर्तते। यदा अहं राजर्षि शाहू महाविद्यालयमध्ये अध्ययनं कर्तुम् आसं तदा एषः महोदयः BA कृते तथा च MA कृते संस्कृतविषयं पाठयितुम् आसीत्। अधुना एषः महोदयः जलगांव इति जनपदे कार्यं करोति। महोदयस्य आगमनम् अस्माकं लातूरनगरे अभवत्। अहं मनसा बहु सन्तुष्टः आनन्दे अभवम्। अनन्तरम् अहं महोदयं मम गृहम् आह्वितवान्। महोदयः अपि उदारमनसा मम विनन्तिं स्वीकृत्य अस्माकं गृहम् आगतवान्। अतः अहं शारदा संस्कृत क्लासेस् परिवारात् अहं स्वयमेव सञ्चालकः अमोल शिंदे महोदयस्य धन्यवादं व्यक्तं करोमि, आभारं व्यक्तं करोमि। धन्यवादः महोदय, स्वागतं भवतः लातूरनगरे। तर्हि अहं भवतः छात्रः अस्मि। मम माध्यमेन मम उपरि भवतः किम् अनुभवः वर्तते, तथा च अस्माकं शारदा संस्कृत क्लासेस् मध्ये बहवः छात्राः आगच्छन्तु, एतस्य अर्थे किमपि वदतु महोदयः। धन्यवादः। भवन्तः सर्वे इदानीं जानन्ति एव यत् अमूल महोदयः अस्माकं छात्रः, प्रियछात्रः अस्ति। अन्यच्च इदानीं संस्कृतसेवां करोति। यतोहि अहम् एतत् न वक्तुम् इच्छामि यत् संस्कृतवर्गं चालयति। संस्कृतवर्गं तु आजीविकार्थं चालनीयमेव, परन्तु एषः महोदयः संस्कृतसेवार्थं सर्वाणि कार्याणि करोति। तर्हि अतः एव महोदयः यद्यपि किञ्चित् कठोरः अस्ति, पुनरपि हृदयेन अतीव कोमलः अस्ति। अन्यच्च सदा सर्वदा एका एव इच्छा भवति यत् अधिकाधिकं संस्कृतवाण्याः केन पद्धत्या सेवा भवेत् इति। तर्हि महोदयः सेवार्थम् उत्सुकः। तर्हि अहं सर्वेभ्यः आह्वयामि यत् सर्वे जनाः पठनार्थं वर्गार्थम् 8मी कक्षातः 12 कक्षापर्यन्तम् अथवा ये BAMS कुर्वन्ति ते व्याकरणार्थम् अत्र आगन्तुं शक्नुवन्ति। अन्यच्च स्वयं पठित्वा अन्यान् अपि प्रेरयितुं शक्नुवन्ति। मम शुभाशंसाः अस्ति। अहं तु इहलोक तथा परलोक उभयत्रापि आशीर्वादं दातुम् इच्छामि। यद् भो एकः शब्दः सुष्ठु प्रयुक्तः स्वर्गे लोके च कामधुक् भवति। भवताम् इह संसारमपि सम्यक् भवेत्। यतोहि अद्य बहुवार्ता सञ्जाता। तर्हि संसारं कथं करणीयं, संसारे कथं वर्तितव्यम्, एतदपि मया यत्किमपि अहं जानामि तद् बोधितमस्ति। अन्यच्च अधुना महोदयस्य इच्छा यत् पालनीयम् अथवा न पालनीयम्। अन्यच्च परलोकस्य कृते अपि यानि अपि वार्ताः, यानि अपि अस्माकं याः अपि चर्चाः अस्माकं मध्ये सञ्जाताः, तत्सर्वविषये यदि महोदयः अपि अन्यच्च भवन्तः सर्वे अपि यदि संस्कृतं पठितुम् इच्छन्ति तर्हि अत्र आगच्छन्तु, संस्कृतं पठन्तु। अन्यच्च अस्माकम् एकं वाक्यमस्ति, सुप्रसिद्धं वाक्यमस्ति, संस्कृतं पठ वैज्ञानिको भव, संस्कृतं वद आधुनिको भव। धन्यवादः। धन्यवादः महोदयः। संस्कृतभाषायाः पूर्णकालिकरूपेण यदा रामदासजी महोदयः अस्माकं लातूरनगरे आसीत्, तेन माध्यमेन अहं संस्कृतभाषां सम्भाषणं कथं करणीयम् इति मार्गदर्शनं स्वीकृतवान्। परन्तु अहं मनसा व्यक्तं करोमि अधुना अस्माकं राजर्षि शाहू महाविद्यालयस्य आदरणीय अखिलेजी शर्मा महोदयेन सह तथा च आदरणीय सोमदेवजी शिंदे महोदयेन सह दूरध्वनि उपरि बहुवारं चर्चां कृतवान्, बहु घण्टापर्यन्तं चर्चां कृतवान्। यत्र यत्र मम प्रमादः अभवन् तत्र तत्र अखिलेजी शर्मा महोदयेन तथा च सोमदेवजी शिंदे महोदयेन ताः प्रमादाः किञ्चित् दूरं कृतवन्तौ। अतः अहं मनसा तेषामपि धन्यवादं व्यक्तं करोमि। धन्यवादः। जयतु भारतं, जयतु संस्कृतं। तथा च सर्वासां संस्कृतशिक्षकाणां तथा च संस्कृतशिक्षिकाणाम् अपि मम विनन्तिं वर्तते
ये केपि संस्कृत अध्यापकाः सन्ति अध्यापिकाः सन्ति विद्यालयमध्ये महाविद्यालयमध्ये तेषां सर्वेषाम् अध्ययनं कर्तव्यं वर्तते। संस्कृतभाषायाम् एव सर्वेषां सर्वेषां छात्राणां कृते अध्यापनस्य कार्यम् अध्ययनस्य कार्यं भवेयुः। धन्यवादः।